श्री रामा जय रामा रघुरामा। श्री गुरुभ्यो नमः। श्री वेंकटेश चरणौ शरणं प्रपद्ये श्रीरामाय नमः। स्वस्ति प्रजाभ्यः लोकंलो प्राणुलन्निंटिकी क्षेमं कलगाली अंदरू सुखंगा उंडाली अनी ओक दिव्यमैनटुवंटि संकल्पंतो देवदेवुडु इच्चिन आनति मेरकु मनं श्रीमद् रामायणं బాలకాండ ప్రవచనాన్ని నిర్వహించుకుంటూ ఉన్నాం। పరమ పవిత్రమైనటువంటి ఈ తిరుమల క్షేత్రంలో నాదనీరాజన మండపంలో స్వామి సాక్షిగా గురుదేవులు శ్రీ హనుమ మనకు ఆచార్య స్థానంలో ఉపదేశం చేస్తూ ఉంటే ప్రతినిత్యం మనం ఏ రకంగా నడుచుకోవాలి, ఏ రకంగా ఆపదల్ని ఎదుర్కోవాలి, ఏ రకంగా సహకారాన్ని సమీకరించుకోవాలి, ఏ రకంగా విజయాన్ని పొంది అజేయంగా నిలవాలి, ఇలాంటి విషయాలన్నీ మనకు బలపం పట్టి పలక మీద అక్షరాలు దిద్దించినంత అనాయాసంగా సులువుగా నేర్పించడానికి మన రాముడు మనకు మధ్యలో అవతరించి మనల్నందర్నీ రక్షించడానికి నడుం కట్టుకున్నటువంటి ఒకానొక శుభతరుణం। అయితే అది త్రేతాయుగం। ఆనాటి కాలంలో ఈ వృత్తాంతాన్ని అంతని నిక్షిప్తం చేసి లోకానికి అందిస్తే ఎంత బాగుంటుంది, వీరందరికీ ఎంత మేలు కలుగుతుంది అని ఒక మెరుపు మెరిసినట్లుగా ఒక దివ్యమైనటువంటి ఆలోచన వాల్మీకి మహర్షికి। వారికి బ్రహ్మగారి ప్రేరణ ఇవన్నీ మనం గతంలో చాలాసార్లు అనుకున్నాం। అలనాటి వాల్మీకి మహర్షి నుంచి ఇప్పటిప్పటి త్యాగరాజ స్వామి వారు ఈ యుగంలో వారే కదా, ఇంకా అధునాతనంగా చెప్పాలి అంటే తులసీదాసు గారు ఇలాంటి మహనీయులెంతో శ్రీరామ కృపకు ప్రతినిధిగా నామాదిరే మీరంతా, లేకపోతే మా పిల్లవాడిని ఆ కాలేజీలో చదివిస్తే అంత గొప్పగా తయారయ్యాడు కనుక మీ పిల్లవాడిని కూడా చదివించండి అని ప్రోత్సహిస్తున్నట్లుగా మనందరికీ ప్రత్యక్షంగా రుజువులు చూపిస్తున్నారు। ఆ శ్రీరాముణ్ణి కొలిచి వృద్ధిలోకి రండి, కష్టాల్ని పోగొట్టుకోండి అని। వీరందరిలో త్యాగరాజ స్వామి వారిది చాలా విలక్షణమైనటువంటి శైలి, చాలా చెప్పలేని భక్తి, వెలకట్టలేని ప్రేమ। అది స్త్రీ పురుషుల మధ్య ఉండేదా, తండ్రి కొడుకుల మధ్య ఉండేదా, గురువు పట్ల శిష్యుడికి ఉండేదా, కాదు తన పట్ల తనకు ఉండేదా, అంటే తను ఆరాధించే రాముడు తానే అనే భావంతో కూడా, ఆ సీతమ్మవారు తానే అనే భావంతో కూడా అనేక రకాలుగా తన హృదయాన్ని ఆవిష్కరిస్తారు త్యాగరాజస్వామి వారు। అలాంటి త్యాగరాజస్వామి వారిని మనం ముందు పెద్దపీట వేసి ఉంచుకుని వారు అందించినటువంటి ఆ కీర్తనల్ని పాడుకుని గురుగారు మాకు కూడా కాస్త ఒకింతైనా సరే భక్తిని ప్రసాదించమని మనం గానార్చనతో మన కార్యక్రమాల్ని మంగళాదులుగా మొదలుపెట్టుకుంటూ ఉంటాం। అటువంటి శుభ తరుణమే ఈనాడు మరొకటి మనకి। ఏమనంటే ఈ బాలకాండ ప్రవచనం మొదలుపెట్టుకుని ఎన్ని రోజులైంది వాళ్ళకి, అంటే 100 రోజులు పూర్తయి, 101వ రోజు మనం మన కథను మొదలుపెట్టుకోబోతున్నాం। ఈనాటి ఈ శుభ తరుణంలో మనం ఇంతవరకు చదువుకున్నటువంటి ఆ సర్గల్ని మధ్యలో మాటలు లేకుండా అంటే అఖండంగా పారాయణం చేసుకోవాలి అని సంకల్పించుకున్నాం। ఇది మన సంకల్పం కాదు, మన దేవదేవుడి సంకల్పం। ఆ సంకల్పాల్ని అడుగులకు మడుగులొత్తుతున్నట్లుగా తూచా తప్పకుండా పాటించేటటువంటి కార్యవర్గం యొక్క సంకల్పం। అలాంటి కార్యవర్గం సూచనల్ని అక్షరాలా పాటించేటటువంటి మన పరిపాలనా వర్గం యొక్క సంకల్పం। వీరందరికీ మించి భక్తజన సంకల్పం
वारी अंदर हृदयाल्लो ईश्वरुडुगा स्वामीगा उन्नटुवंटि मन श्रीराम संकल्पं वच्चि वच्चि चिवरिकि अक्कडिके वस्तुंदि अदि ई रकंगा मन श्रीरामचंद्रुडु परिवार समेतुडै ये अश्वमेध महामंडपमंदु उपविष्टुडै तन पिल्लल द्वारा आ कार्यक्रम योक्क मध्यलो अंटे सवनमुल योक्क अंतरंलो ये मिगता अंतरायालु राकुंडा ये राम कथनु विन्नारो आ कथनु मनं प्रवचन रूपंगा निन्नटि वरकु चेप्पुकुंटे मरी ईनाटि रोजुन आ कोंत भागान्नि मंत्रात्मकंगा पारायणं चेसुकोबोतुन्नां मनं तलपेट्टिनटुवंटि श्रीमद् रामायणं बालकांड अखंड पारायणाल्लो అవి 16 పారాయణములుగా ఉంటే ఇది 3వ పారాయణం మరి ఈనాటి పారాయణకి మీరంతా కూడా పరమ భక్తి శ్రద్ధలతో సంసిద్ధంగా ఉన్నారా అయితే ఇంకా ఆలస్యమేమి మన రాముణ్ణి మంగళంతో అందంగా కీర్తించి మన కథకు సిద్ధపడదాం మనం ఇంతవరకు చెప్పుకున్నటువంటి కథా భాగంలో ఒకానొక సందర్భంలో దశరథులకు సంతానం లేక విలవిల్లాడుతూ ఉండేటటువంటి ఘటన మొదలుపెట్టి అశ్వమేధ క్రతువు వరకు మన కథ సాగుతోంది దశరథుడంతటి వారికి కూడా కష్టాలు తప్పలేదు లేదా ఒకానొక కొరత తీరని సందర్భం ఏర్పడింది అప్పుడు వయస్సు అడ్డురాలేదు నిరుత్సాహపడలేదు నా ప్రాప్తం ఇంతే అని ఊరకుండి పోలేదు మరి మంచి సంకల్పం చేయడం భగవంతుడి పట్ల అమితమైనటువంటి ప్రేమ గురువుల పట్ల ఎప్పటికీ గురి తప్పని రీతిలో ఒక గొప్ప గురి మరి ఆ దైవానుగ్రహం ఉండి ఈ గురువుల కృప కటాక్షం ఉండి సుమంత్రులు లాంటి నమ్మిన బంటు సహకారంగా ఉంటే అంతటి వ్యక్తికి కూడా ఏ విధమైనటువంటి అంటే అంతటి వ్యక్తికి కూడా అంటే 60,000 సంవత్సరాల పైబడిన ఆ ముదుసలి ప్రాయంలో కూడా పడుచు ప్రాయంలో పొందదలిచినటువంటి పొందవలసినటువంటి సంతానాన్ని పొందగలగడం అంటే అంత సామాన్యమైనది కాదు కదా కనుక అంతటి వ్యక్తికి కూడా ఎలా అలవోకగా ఆ పరమాత్మ ఇష్టసిద్ధిని ఎంత గొప్పగా కలిగించారనేది మనకు చాలా మిక్కిలి ఆదర్శప్రాయం రోమపాదుల వారు ఒక మంచి సంకల్పం చేసినదే తడవుగా మరి ఆ ఋష్యశృంగుల వారిని అక్కడ అడుగు పెట్టించినందే ఆలస్యంగా సువృష్టి కురవడం అందరూ సంతోషంగా ఉండడం ఋష్యశృంగుల వారు ఆ శాంతమ్మ వీరందరి యొక్క ఆ దాంపత్య వైభవం ఆ కళ్యాణోత్సవం వారికి స్వాగతం పలకడం ఇలాంటి అనేక అనేక అంశాలన్నీ మనం ఎంతో విడమరచి వివరించుకున్నాం అలాంటి ఘటనలన్నీ మరొక్కసారి తలుచుకుంటూ అఖండంగా మన పారాయణం ప్రారంభించుకుందాం దీనికి అంతకీ కారకులైనటువంటి మహనీయులు త్రిమూర్తి స్వరూపులు మన గురువులు ఆ గురువులకి ఆ గురువుల రూపంలో ఉన్నటువంటి మన కోనేటి రాయుడికి భక్తిగా మొక్కి తదభిన్నుడైనటువంటి మన రామచంద్ర ప్రభువు సపరివారంగా మనల్ని పరిపూర్ణంగా అనుగ్రహించాలి అని ప్రధానమైనటువంటి భక్తి భావనతో వేరే ఏ ఇతరమైన మాట లేకుండా ప్రతి ఇంట ప్రతి నోట అవకాశం ఉన్నంతలో ఒకటే మాట రామాయణ కథ గానం అనేది అనేలాగా మనం ఈ కార్యక్రమాన్ని నిర్వహించుకుందాం అందరం కలిసి గురు ప్రార్థనతో ఆరంభించుకుందాం శ్రీ గురు ధ్యానం గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురుస్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః శ్రీనివాస ధ్యానం శ్రీ వేంకటాచలాధీశం శ్రీయాధ్యాసిత వక్షసం శ్రీతచేతన మందారం శ్రీనివాసమహం భజే అథ సంకల్పః శ్రీమదాదివరాహ క్షేత్రే విరాజమానస్య శ్రీ పద్మావతి జానే అఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీరామచంద్ర రూపాంతరస్య భగవతః
वेंकटेश्वर स्वामिनः सन्निधौ हनुमत् सीता लक्ष्मण भरत शत्रुघ्न परिवार समेत श्री रामचंद्र परब्रह्मणः परिपूर्णानुग्रहेण अस्मिन् भुवने अतिशीघ्रमेव विशोचिका क्रिमे विनाशनार्थं भारतवर्षस्य अभिवृद्धौ निमग्नानां विद्या वित्त वाणिज्य कृषि वैद्य वैज्ञानिक देश रक्षणादि रंगेषु विद्यमानानां आस्तिक महाजनानां सर्वेषां सकुटुंबानां आयुरारोग्यैश्वर्य सद्बुद्धि इत्यादि सर्वशुभ फल प्राप्त्यर्थं तेषां सर्वतो मुखाभिवृद्धि द्वारा श्री राम राज्यस्य पुनर्व्यवस्थापनार्थं अनूढानां शीघ्रमेव विवाह सिद्ध्यर्थं दंपतीनां अनुकूल दाम्पत्य सिद्ध्यर्थं संतानार्थिनां शीघ्रमेव सत्संतान प्राप्त्यर्थं ततः पितृदेवता प्रीत्यर्थं गोसंरक्षणार्थं च सकल संपत्प्रदे श्रीमद्वाल्मीकि रामायणांतर्गते बालकांडे अष्टम सर्गतः त्रयोदश सर्गांत श्लोक पारायणं तथा श्रीमद्योग वासिष्ठे विशोचिका महामारी निवारकस्य महामंत्रस्य पारायणं धन्वंतरि मंत्र पारायणं च अन्योन्य साहाय्येन आचार्य मुखेन करिष्यामहे श्री वाल्मीकि प्रार्थना वाल्मीकेर्मुनि सिंहस्य कवितावनचारिणः श्रृण्वन् रामकथानादं को न याति परां गतिं श्री आञ्जनेय प्रार्थना यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकांजलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसांतकं श्रीरामायण प्रार्थना वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेद प्रातेत सादासीत् साक्षात् रामायणात्मना श्रीराम प्रार्थना आपदामपहर्तारं दातारं सर्वसंपदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं श्रीरामचंद्र परब्रह्मणे नमः।
अथ श्रीमद्वाल्मीकि रामायणे आदिकाव्ये बालकाण्डे अष्टमः सर्गः तस्यत्वेवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थन्तप्यमानस्य नासीद्वंशकरः सुतः चिन्तयानस्य तस्यैवं बुद्धिरासीन्महात्मनः सुतार्थी वाजिमेधेन किमर्थं न यजाम्यहम् सनिश्चितां मतिं कृत्वा यष्टव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः ततो ब्रवीदिदं राजा सुमन्त्रं मन्त्रिसत्तमम् शीघ्रमानय मे सर्वान् गुरुंस्तान् सपुरोहितान् ततः सुमन्त्रस्त्वरितम् गत्वा त्वरितविक्रमः समानयत् सतान् सर्वान् समस्तान् वेदपारगान् सुयज्ञं वामदेवञ्च जाबालिमथकाश्यपम् पुरोहितं वसिष्ठञ्च केचान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं वाक्यं श्लक्ष्णमथाब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखम् तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामम् बुद्धिरत्र विचार्यताम् ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऊचुश्च परमप्रीताः सर्वे दशरथं वचः संभारा संभ्रियन्तां ते
पुरगश्च विमुच्यताम् पुरगश्च विमुच्यताम् सर्वधा प्राप्स्यसे पुत्रान् सर्वधा प्राप्स्यसे पुत्रान् अभिप्रेतांश्च पार्थिवा अभिप्रेतांश्च पार्थिवा यस्य ते धार्मिकी बुद्धिः यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता इयं पुत्रार्थमागता ततः प्रीतो भवद्राजा ततः प्रीतो भवद्राजा श्रुत्वैतद्विजभाषितम् श्रुत्वैतद्विजभाषितम् अमात्यांश्चाब्रवीद्राजा अमात्यांश्चाब्रवीद्राजा हर्षपर्याकुलेक्षणः हर्षपर्याकुलेक्षणः संभाराः संभ्रियन्तां मे संभाराः संभ्रियन्तां मे गुरूणां वचनादिह गुरूणां वचनादिह समर्थाधिष्ठितश्चाश्वः समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम् सोपाध्यायो विमुच्यताम् सरैवाश्चोत्तरे तीरे सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् यज्ञभूमिर्विधीयताम् शान्तयश्चाभिवर्धन्ताम् शान्तयश्चाभिवर्धन्ताम् यथा कल्पं यथा विधि यथा कल्पं यथा शक्यः प्राप्तुमयं यज्ञः शक्यः प्राप्तुमयं यज्ञः सर्वेणापि महीक्षिता सर्वेणापि महीक्षिता नापराधो भवेत् कष्टः नापराधो भवेत् कष्टः यद्यस्मिन् क्रतुसत्तमे यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्तेऽत्र छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः विद्वांसो ब्रह्मराक्षसाः निहतस्य च यज्ञस्य निहतस्य च यज्ञस्य सद्यः कर्ता विनश्यति सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते क्रतुरेष समाप्यते तथा विधानं क्रियताम् विधानं क्रियता समर्थाः करणेष्विह समर्थाः करणेष्विह तथेति चाब्रुवन् सर्वे तथेति चाब्रुवन् सर्वे मन्त्रिणः प्रत्यपूजयन् मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यम् पार्थिवेन्द्रस्य तद्वाक्यम् यथा ज्ञप्तं निशम्यते यथा ज्ञप्तं निशम्यते तथा द्विजास्ते धर्मज्ञाः तथा द्विजास्ते धर्मज्ञाः वर्धयन्तो नृपोत्तमम् वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथा गतम् पुनर्जग्मुर्यथा गतम् विसर्जयित्वा तान् विप्रान् विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् सचिवानिदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयम् ऋत्विग्भिरुपदिष्टोऽयम् यथावत् क्रतुराप्यताम् यथावत् क्रतुराप्यताम् इत्युक्त्वा नृपशार्दूलः इत्युक्त्वा नृपशार्दूलः सचिवान् समुपस्थितान् सचिवान् समुपस्थितान् विसर्जयित्वा स्वं वेश्म विसर्जयित्वा संवेश्म प्रविवेश महाद्युतिः प्रविवेश महाद्युतिः ततः स गत्वा ताः पत्नीः ततः स गत्वा ताः पत्नीः नरेन्द्रो हृदयप्रियाः नरेन्द्रो हृदयप्रियाः उवाच दीक्षा
दीक्षां विशत उवाच दीक्षां विशत यक्ष्येहं सुतकारणात् यक्ष्येहं सुतकारणात् तासां तेनातिकान्तेन तासां तेनातिकान्तेन वचनेन सुवर्चसां वचनेन सुवर्चसां मुखपद्मान्यशोभन्त मुखपद्मान्यशोभन्त पद्मानीव हिमात् ये पद्मानीवहिमात्यये इत्यार्षे श्रीमद्वाल्मीकिरामायणे श्रीमद्वाल्मीकिरामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे अष्टमसर्गः अष्टमसर्गः अथ श्रीमद्रामायणे अथ श्रीमद्रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे नवमः सर्गः नवमः सर्गः एतच्छ्रुत्वा रहस्यूतः राजानमिदमब्रवीत् राजानमिदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयम् ऋत्विग्भिरुपदिष्टोऽयम् पुरा वृत्तो मया श्रुतः पुरा वृत्तो मया श्रुतः सनत्कुमारो भगवान् सनत्कुमारो भगवान् पूर्वं कथितवान् कथाम् पूर्वं कथितवान् कथाम् ऋषीणां सन्निधौ राजन् ऋषीणां सन्निधौ राजन् तव पुत्रागमं प्रति तव पुत्रागमं प्रति कश्यपस्य तु पुत्रोऽस्ति कश्यपस्य तु पुत्रोऽस्ति विभण्डक इति श्रुतः विभण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातः ऋष्यशृङ्ग इति ख्यातः तस्य पुत्रो भविष्यति तस्य पुत्रो भविष्यति सवने नित्यसंवृद्धः सवने नित्यसंवृद्धः मुनिर्वनचरः सदा मुनिर्वनचरः सदा नान्यं जानाति विप्रेन्द्रः नान्यं जानाति विप्रेन्द्रः नित्यं पित्रनुवर्तनात् नित्यं पित्रनुवर्तनात् द्वैविध्यं ब्रह्मचर्यस्य द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः भविष्यति महात्मनः लोकेषु प्रथितं राजन् लोकेषु प्रथितं राजन् विप्रैश्च कथितं सदा विप्रैश्च कथितं सदा तस्यैवं वर्तमानस्य तस्यैवं वर्तमानस्य कालः समभिवर्तत कालः समभिवर्तत अग्निं शुश्रूषमाणस्य अग्निं शुश्रूषमाणस्य पितरं च यशस्विनम् पितरं च यशस्विनम् एतस्मिन्नेव काले तु एतस्मिन्नेव काले तु रोमपादः प्रतापवान् रोमपादः प्रतापवान् अङ्गेषु प्रथितो राजा अङ्गेषु प्रथितो राजा भविष्यति महाबलः भविष्यति महाबलः तस्य व्यतिक्रमाद्राज्ञः तस्य व्यतिक्रमाद्राज्ञः भविष्यति सुदारुणा भविष्यति सुदारुणा अनावृष्टिः सुघोरा वै अनावृष्टिः सुघोरा वै सर्वभूतभयावः सर्वभूतभयावः अनावृष्ट्यान्तु वृत्तायाम् अनावृष्ट्यान्तु वृत्तायाम् राजा दुःखसमन्वितः राजा दुःखसमन्वितः ब्राह्मणाच्छ्रुतवृत्त ंश्च ब्राह्मणाश्रुतवृद्धांश्च समानीय प्रवक्ष्यति समानीय प्रवक्ष्यति भवन्तः श्रुतधर्माणः भवन्तः श्रुतधर्माणः लोकचारित्रवेदिनः लोकचारित्रवेदिनः समादिशन्तु नियमम् समादिशन्तु नियमम् प्रायश्चित्तं यथा भवेत् प्रायश्चित्तं यथा भवेत्
वक्ष्यन्ति ते महीपालम् वक्ष्यन्ति ते महीपालम् ब्राह्मणा वेदपारगाः ब्राह्मणा वेदपारगाः विभण्डकसुतं राजन्ने विभण्डकसुतं राजन्ने सर्वोपायैरिहानय सर्वोपायैरिहानय आनाय च महीपाल आनाय च महीपाल ऋष्यशृङ्गं सुसत्कृतं ऋष्यशृङ्गं सुसत्कृतं प्रयच्छ कन्यां शान्तां वै प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते राजा चिन्तां प्रपत्स्यते तेनोपायेन वैशक्यम् तेनोपायेन वैशक्यम् इहानेतुं सवीर्यवान् इहानेतुं सवीर्यवान् ततो राजा विनिश्चित्य ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान् सह मन्त्रिभिरात्मवान् पुरोहितममात्यांश्च पुरोहितममात्यांश्च ततः प्रेष्यति सत्कृतान् ततः प्रेष्यति सत्कृतान् ते तु राज्ञो वचः श्रुत्वा ते तु राज्ञो वचः श्रुत्वा यथिता विनतानाः यथिता विनतानाः न गच्छेम ऋषेर्भीताः गच्छेम ऋषेर्भीताः अनुनेष्यन्ति तन्नृपम् अनुनेष्यन्ति तन्नृपम् वक्ष्यन्ति चिन्तयित्वा ते वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश्च तत्क्षमान् तस्योपायांश्च तत्क्षमान् आनेष्यामो वयं विप्रम् आनेष्यामो वयं विप्रम् न च दोषो भविष्यति न च दोषो भविष्यति एवमङ्गाधिपेनैव एवमङ्गाधिपेनैव गणिकाभिर्ऋषेः सुतः गणिकाभिर्ऋषेः सुतः आनीतो वर्षयद्देवः आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता ऋष्यशृङ्गस्तु जामाता पुत्रांस्तव विधास्यति पुत्रांस्तव विधास्यति सनत्कुमार कथितम् सनत्कुमार कथितम् एतावद्व्याहृतं मया एतावद्व्याहृतं मया अथ हृष्टो दशरथः अथ हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत सुमन्त्रं प्रत्यभाषत यथर्ष्यशृङ्गस्त्वानीतः यथर्ष्यशृङ्गस्त्वानीतः विस्तरेण त्वयोच्यताम् विस्तरेण त्वयोच्यताम् इत्यार्षे इत्यार्षे श्रीमद्वाल्मीकि रामायणे श्रीमद्वाल्मीकि रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे नवमः सर्गः नवमः सर्गः अधा श्रीमद्वाल्मीकि रामायणे श्रीमद्वाल्मीकि रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे दशमः सर्गः दशमः सर्गः सुमन्त्रश्चोदितो राज्ञा सुमन्त्रश्चोदितो राज्ञा प्रोवाचेदं वचस्तथा प्रोवाचेदं वचस्तथा यथर्ष्यशृङ्गस्त्वानीतः यथर्ष्यशृङ्गस्त्वानीतः शृणु मे मन्त्रिभिः सह शृणु मे मन्त्रिभिः सह
रोमपादमुवाचेदम् रोमपादमुवाचेदम् सहमात्यपुरोहितः सहमात्यपुरोहितः उपायोनिरपायोयम् उपायोनिरपायोयम् अस्माभिरभिचिन्तितः अस्माभिरभिचिन्तितः ऋष्यशृङ्गो वनचरः ऋष्यशृङ्गो वनचरः तपस्वाध्यायने रतः तपस्वाध्यायने रतः अनभिज्ञः स नारीणाम् अनभिज्ञः स नारीणाम् विषयाणाम् सुखस्य च विषयाणाम् सुखस्य च इन्द्रियार्थैरभिमतैः इन्द्रियार्थैरभिमतैः नरचित्तप्रमाधिभिः नरचित्तप्रमाधिभिः पुरमानाय इष्यामः पुरमानाय इष्यामः क्षिप्रं चाध्यवसीयताम् क्षिप्रं चाध्यवसीयताम् गणिकास्तत्र गच्छन्तु गणिकास्तत्र गच्छन्तु रूपवत्यस्वलङ्कृताः रूपवत्यस्वलङ्कृताः प्रलोभ्यविविधोपायैः प्रलोभ्यविविधोपायैः आनयिष्यन्ति सत्कृताः आनयिष्यन्ति सत्कृताः श्रुत्वा तथेति राजा च श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितम् प्रत्युवाच पुरोहितम् पुरोहितो मन्त्रिणश्च पुरोहितो मन्त्रिणश्च तथा चक्रुश्च ते तदा तथा चक्रुश्च ते तदा वारमुख्यास्तु तच्छ्रुत्वा वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविविशुर्महत् वनं प्रविविशुर्महत् आश्रमस्याविदूरेऽस्मिन् आश्रमस्याविदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने यत्नं कुर्वन्ति दर्शने ऋषिपुत्रस्य धीरस्य ऋषिपुत्रस्य धीरस्य नित्यमाश्रमवासिनः नित्यमाश्रमवासिनः पितुः सनित्यसन्तुष्टः पितुः सनित्यसन्तुष्टः नातिचक्राम चाश्रमात् नातिचक्राम चाश्रमात् नतेन जन्म प्रभृति नतेन जन्म प्रभृति दृष्टपूर्वं तपस्विना दृष्टपूर्वं तपस्विना स्त्रीवा पुमान् वा यच्चान्यत् स्त्रीवा पुमान् वा यच्चान्यत् सर्वं नगरराष्ट्रजम् सर्वं नगरराष्ट्रजम् ततः कदाचित् तं देशम् ततः कदाचित् तं देशम् आजगामयदृच्छया आजगामयदृच्छया विभण्डकसुतस्तत्र विभण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः ताश्चापश्यद्वराङ्गनाः ताश्चित्रवेषाः प्रमदाः ताश्चित्रवेषाः प्रमदाः गायन्त्यो मधुरस्वरैः गायन्त्यो मधुरस्वरैः ऋषिपुत्रमुपागम्य ऋषिपुत्रमुपागम्य सर्वा वचनमब्रुवन् सर्वा वचनमब्रुवन् कस्त्वं किं वर्तसे ब्रह्मन् कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयं ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने घोरे एकस्त्वं विजने घोरे वने चरसि शंसनः वने चरसि शंसनः अदृष्टरूपास्तास्तेन अदृष्टरूपास्तास्तेन काम्यरूपा वने स्त्रियः काम्यरूपा वने स्त्रियः हार्दात्तस्य मतिर्जाता हि आर्धात्तस्य मतिर्जाता हि आख्यातुं पितरं स्वकम् आख्यातुं पितरं स्वकम् पिता विभण्डकोऽस्माकम् पिता विभण्डकोऽस्माकम् तस्याहं सुत औरसः तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातम् ऋष्यशृङ्ग इति ख्यातम् नाम कर्म च मे भुवि नाम कर्म च मे भुवि इहाश्रमपदोऽस्माकम् इहाश्रमपदोऽस्माकम् समीपे शुभदर्शनाः समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै करिष्येवोऽत्र
भूजां वै सर्वेषां विधिपूर्वकम् ऋषिपुत्रवचश्रुत्वा सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुम् जग्मुः सर्वाश्च ते नताः आगतानां ततः पूजाम् ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदं मूलमिदं फलम् प्रतिगृह्य च तां पूजाम् सर्वा एव समुत्सुकाः ऋषेर्भीतास्तु शीघ्रं ताः गमनाय मतिं दधुः अस्माकमपि मुख्यानि फलानीमानि वै गृहाण प्रतिभद्रन्ते भक्षयस्व च माचिरम् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् शुभान् तानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् आपृच्छ्य च तदा विप्रम् व्रतचर्यां निवेद्य च गच्छन्ति स्मापदेशात्ताः भीतास्तस्य पितुस्त्रियः गतासुतासु सर्वासु तास्य पश्यात्मजो द्विजः अस्वस्थहृदयश्चासीत् दुःखं स्म परिवर्तते ततो परेद्युस्तं देशम् आजगामसवीर्यवान् मनोज्ञा यत्र तादृष्टाः वारमुख्यास्वलङ्कृताः दृष्ट्वैव च तदा विप्रम् आयान्तं हृष्टमानसाः उपसृत्य ततः सर्वाः तास्तमूचुरिदं वचः ये ह्याश्रमपदं सौम्य यस्माकमिति चाब्रुवन् तत्राप्येष विधि श्रीमान् विशेषेण भविष्यति श्रुत्वा तु वचनं तासाम् सर्वासां हृदयङ्गमम् गमनाय मतिं चक्रे तं च निन्युस्तदा स्त्रियः तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः जगत्प्रह्लादयं स्तदा वर्षेणैवागतं विप्रम् विषयं स्वं नराधिपः
प्रत्युद्गम्य मुनिं प्रह्वः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः शिरसा च महीं गतः अर्घ्यं च प्रददौ तस्मै अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः न्यायतः सुसमाहितः भव्ये वव्रे प्रसादं विप्रेन्द्रान् वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशत् मा विप्रं मन्युराविशत् अन्तःपुरं प्रविश्यास्मै अन्तःपुरं प्रविश्यास्मै कन्यां दत्त्वा यथा विधि कन्यां दत्त्वा यथा विधि शान्तां शान्तेन मनसा शान्तां शान्तेन मनसा राजा हर्षमवापसः राजा हर्षमवापसः एवं सन्न्यवसत्तत्र एवं सन्न्यवसत्तत्र सर्वकामैः सुपूजितः सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजः ऋष्यशृङ्गो महातेजः शान्तया सह भार्यया शान्तया सह भार्यया इत्यार्षे इत्यार्षे श्रीमद्वाल्मीकि रामायणे श्रीमद्वाल्मीकि रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे दशमः सर्गः दशमः सर्गः अथ श्रीमद्वाल्मीकि रामायणे अथ श्रीमद्वाल्मीकि रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे एकादशः सर्गः एकादशः सर्गः भूय एव च राजेन्द्र भूय एव च राजेन्द्र शृणु मे वचनं हितम् शृणु मे वचनं हितम् यथा सदेव प्रवरः यथा सदेव प्रवरः तथा यामेवमब्रवीत् तथा यामेवमब्रवीत् इक्ष्वाकूणाङ्कुले जातः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः भविष्यति सुधार्मिकः राजा दशरथो नाम राजा दशरथो नाम श्रीमान् सत्यप्रतिश्रवः श्रीमान् सत्यप्रतिश्रवः अङ्गराजेन सख्यं च अङ्गराजेन सख्यं च तस्य राज्ञो भविष्यति तस्य राज्ञो भविष्यति कन्या चास्य महाभागाः कन्या चास्य महाभागाः शान्ता नाम भविष्यति शान्ता नाम भविष्यति पुत्रस्त्वङ्गस्य राज्ञस्तु पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः रोमपाद इति श्रुतः अङ्गराजं दशरथः अङ्गराजं दशरथः गमिष्यति महायशाः गमिष्यति महायशाः अनपत्योऽस्मि धर्मात्मन् अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः आहरे तत्त्वया ज्ञप्तः सन्तानार्थं कुलस्य च सन्तानार्थं कुलस्य च श्रुत्वा राज्ञोऽथ तद्वाक्यम् श्रुत्वा राज्ञोऽथ तद्वाक्यम् मनसा स विचिन्त्य च मनसा स विचिन्त्य च प्रदास्यते पुत्रवन्तम् प्रदास्यते पुत्रवन्तम् शान्ता भर्तारमात्मवान् शान्ता भर्तारमात्मवान् प्रतिगृह्य च तं विप्रम् प्रतिगृह्य च तं विप्रम् स राजा विगतज्वरः राजाविगतज्वरः आहरिष्यति तं यज्ञम् आहरिष्यति तं यज्ञम् प्रहृष्टेनान्तरात्मना प्रहृष्टेनान्तरात्मना तं
पञ्चराजा दशरथः पञ्चराजा दशरथः यष्टुकामकृताञ्जलिः यष्टुकामकृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठं ऋष्यशृङ्गं द्विजश्रेष्ठं वरयिष्यति धर्मवित् वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च जनेश्वरः स्वर्गार्थं च जनेश्वरः लभते च सतं कामं लभते च सतं कामं विप्रमुख्यात् विशां पतिः विप्रमुख्यात् विशां पतिः पुत्राश्चास्य भविष्यन्ति पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः वंशप्रतिष्ठानकराः सर्वलोकेषु विश्रुताः सर्वलोकेषु विश्रुताः एवं सदेव प्रवरः एवं सदेव प्रवरः पूर्वं कथितवान् कथां पूर्वं कथितवान् कथां सनत्कुमारो भगवान् सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः पुरा देवयुगे प्रभुः सत्त्वं पुरुषशार्दूल सत्त्वं पुरुषशार्दूल तमानयसु सत्कृतं तमानयसु सत्कृतं स्वयमेव च राजेन्द्र स्वयमेव च राजेन्द्र गत्वा सबलवाहनः गत्वा सबलवाहनः हनुमान्यवसिष्ठं च हनुमान्यवसिष्ठं च सूतवाक्यं निशम्य च सूतवाक्यं वसिष्ठेनाभ्यनुज्ञातः वसिष्ठेनाभ्यनुज्ञातः राजा सम्पूर्णमानसः राजा सम्पूर्णमानसः शान्तः पुरः सहामात्यः शान्तः पुरः सहामात्यः प्रययौ यत्र सद्विजः प्रययौ यत्र सद्विजः वनानि सरितश्चैव वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः व्यतिक्रम्य शनैः शनैः अभिचक्राम तं देशम् अभिचक्राम तं देशम् यत्र वै मुनिपुङ्गवः यत्र वै मुनिपुङ्गवः आसाद्य तं द्विजश्रेष्ठम् आसाद्य तं द्विजश्रेष्ठम् रोमपादसमीपगम् रोमपादसमीपगम् ऋषिपुत्रं ददर्शादौ ऋषिपुत्रं ददर्शादौ दीप्यमानमिवानलम् दीप्यमानमिवानलम् ततो राजा यथान्यायम् ततो राजा यथान्यायम् पूजाञ्चक्रे विशेषतः पूजाञ्चक्रे विशेषतः सखित्वा तस्य वैराग्यः सखित्वा तस्य वैराग्यः प्रहृष्टेनान्तरात्मना प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातम् रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते ऋषिपुत्राय धीमते सख्यं सम्बन्धकं चैव सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयते तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्तेन एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः सहोषित्वा नरर्षभः सप्ताष्टदिवसान् राजा सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् राजानमिदमब्रवीत् शान्ता तव सुता राजन् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते सह भर्त्रा विशाम्पते मदीयन्नगरं यातु मदीयं नगरं यातु कार्यं हि महदुद्यतम् कार्यं हि महदुद्यतम् तथेति राजा संश्रुत्य तथेति राजा संश्रुत्य गमनन्तस्य धीमतः गमनन्तस्य धीमतः उवाच वचनं विप्रम् उवाच वचनं विप्रम् गच्छत्वं सह भार्यया गच्छत्वं सह भार्यया
ऋषिपुत्रः प्रतिश्रुत्या तथेत्याह नृपं तदा सनृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य चोरसा ननन्द दुर्दशरथः रोमपादश्च वीर्यवान् ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः पौरेभ्यः प्रेषयामास दूतान् वै शीघ्रगामिनः क्रीडतान्नगरं सर्वं क्षिप्रमेव स्वलङ्कृतम् धूपितं सिक्तसंमृष्टम् पताकाभिरलङ्कृतम् ततः प्रहृष्टाः पौरास्ते श्रुत्वा राजानमागतम् तथा प्रचक्रुस्तत्सर्वम् राज्ञा यत्प्रेषितं तदा ततस्वलङ्कृतं राजा नगरं प्रविवेशः शङ्खदुन्दुभिनिर्घोषैः पुरस्कृत्य द्विजर्षभम् ततः प्रमुदिताः सर्वे दृष्ट्वा तन्नागराद्विजम् प्रवेश्यमानं सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा अन्तःपुरं प्रवेश्यैनम् पूजां कृत्वा विधानतः कृतकृत्यं तदात्मानम् मेने तस्योपवाहनात् अन्तःपुरस्त्रिजः सर्वाः शान्तान् दृष्ट्वा तथा गताम् सह भर्त्रा विशालाक्षीम् प्रीत्यानन्दमुपागमन् पूज्यमाना च ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित् कालं सहर्त्विजा इत्यार्षे श्रीमद्वाल्मीकिरामायणे आदिकाव्ये बालकाण्डे एकादशः सर्गः अथ श्रीमद्वाल्मीकिरामायणे आदिकाव्ये बालकाण्डे द्वादशः सर्गः ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ततः प्र
प्रसाद्य शिरसा ततः प्रसाद्य शिरसा तं विप्रं देववर्णिनं यज्ञाय वरयामास संतानार्थं कुलस्य वै तथेति च स राजानम् उवाच च सुसत्कृतः संभाराः संभ्रियन्तां ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् ततो राजा ब्रवीद्वाक्यम् सुमन्त्रं मन्त्रिसत्तमम् सुमन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः सुयज्ञं वामदेवं च जाबालिमधकाश्यपम् पुरोहितं वसिष्ठं च ये चाप्यन्ये द्विजातयः ततः सुमन्त्रस्त्वरितम् गत्वा त्वरितविक्रमः समानयत्सतान् विप्रान् समर्थान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तम् श्लक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखम् तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा ऋषिपुत्रप्रभावेन कामान् प्राप्स्यामि चाप्यहम् ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऋष्यशृङ्गपुरोगाश्च प्रत्यूचुर्नृपतिं तदा संभाराः संभ्रियन्तां ते तुरगश्च विमुच्यताम् सर्वधा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् धार्मिकी बुद्धिः इयं पुत्रार्थमागता ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् अमात्यांश्चाब्रवीद्राजा हर्षेणेदं सुभाक्षरम् गुरूणां वचनाच्छीघ्रम् संभाराः संभ्रियन्तु मे समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम् स
सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् शान्तयश्चाभिवर्धन्ताम् यथा कल्पं यथा विधि चक्यः कर्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टः यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः विघ्नितस्य हि यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते तथा विधानं क्रियताम् समर्थाः करणेष्विह तथेति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यम् यथा ज्ञप्तमकुर्वता ततो द्विजास्ते धर्मज्ञम् अस्तु वन्पार्थिवर्षभम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथागतम् गतेष्वधद्विजाग्र्येषु मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वं वेश्म प्रविवेश महाद्युतिः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये बालकाण्डे द्वादशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये बालकाण्डे त्रयोदशः सर्गः पुनः प्राप्ते वसन्ते तु पूर्णः संवत्सरो भवति प्रसवार्थं गतो यष्टुम् हयमेधेन वीर्यवान् अभिवाद्य वसिष्ठं च न्यायतः प्रतिपूज्य च अब्रवीत् प्रसृतं वाक्यम् प्रसवार्थं द्विजोत्तमम् यज्ञो मे क्रीडतां ब्रह्मन् यथोक्तं मुनिपुङ्गव यथा न विघ्नः क्रीडते यज्ञाङ्गेषु विधीयताम् भवान् स्निग्धः सुहृन्मह्यम् गुरुश्च परमो महान् ओढव्यो भवता चैव धारो यज्ञस्य चोद्यतः तथेति च स राजानम् अब्रवीद्विज सत्तमः करिष्ये सर्वमेवैतत् भवता यत्समर्थितम् ततो ब्रवीद्विजान् वृद्धान्
द्विजान् वृद्धान् यज्ञकर्मसु निष्ठितानि यज्ञकर्मसु निष्ठितानि स्थापत्ये निष्ठितांश्चैव स्थापत्ये निष्ठितांश्चैव वृद्धान् परमधार्मिकानि वृद्धान् परमधार्मिकानि कर्मान्तिकान् शिल्पकरानि कर्मान्तिकान् शिल्पकरानि वर्धकीन् खनकानपि वर्धकीन् खनकानपि गणकान् शिल्पिनश्चैव गणकान् शिल्पिनश्चैव तथैव नटनर्तकानि तथैव नटनर्तकानि तथा शुचीन् शास्त्रविदः तथा शुचीन् शास्त्रविदः पुरुषान् सुबहुश्रुतानि पुरुषान् सुबहुश्रुतानि यज्ञकर्म समीहन्ताम् यज्ञकर्म समीहन्ताम् भवन्तो राजशासनादि भवन्तो राजशासनादि इष्टका बहु साहस्रीः इष्टका बहु साहस्रीः शीघ्रमानीयतामिति शीघ्रमानीयतामिति औपकार्याः क्रीडन्ताञ्च औपकार्याः क्रियन्ताञ्च राज्ञां बहुगुणान्विताः राज्ञां बहुगुणान्विताः ब्राह्मणावसथाश्चैव ब्राह्मणावसथाश्चैव कर्तव्याशतशुभाः कर्तव्याशतशुभाः भक्ष्यान्नपानैर्बहुभिः भक्ष्यान्नपानैर्बहुभिः समुपेताः सुनिष्ठिताः समुपेताः सुनिष्ठिताः तथा पौरजनस्यापि तथा पौरजनस्यापि कर्तव्या बहुविस्तराः कर्तव्या बहुविस्तराः आवासा बहुभक्ष्या वै आवासा बहुभक्ष्या वै सर्वकामैरुपस्थिताः सर्वकामैरुपस्थिताः तथा जानपदस्यापि तथा जानपदस्यापि जनस्य बहुशोभनम् जनस्य बहुशोभनम् दातव्यमन्नं विधिवत् दातव्यमन्नं विधिवत् सत्कृत्य न तु लीलया सत्कृत्य न तु लीलया सर्ववर्णा यथा पूजाम् सर्ववर्णा यथा पूजा प्राप्नुवन्ति सुसत्कृताः प्राप्नुवन्ति सुसत्कृताः न चावज्ञा प्रयोक्तव्या न चावज्ञा प्रयोक्तव्या कामक्रोध वशादपि कामक्रोधवशादपि यज्ञकर्मणि ये व्यग्राः यज्ञकर्मणि ये व्यग्राः पुरुषाः शिल्पिनस्तथा पुरुषाः शिल्पिनस्तथा तेषामपि विशेषेण तेषामपि विशेषेण पूजा कार्या यथा क्रमम् पूजा कार्या यथा क्रमम् तेजस्युः संभृताः सर्वे तेजस्युस्संभृताः सर्वे वसुभिर्भोजनेन च वसुभिर्भोजनेन च यथा सर्वं सुविहितम् यथा सर्वं सुविहितम् न किञ्चित् परिहीयते न किञ्चित् परिहीयते तथा भवन्तः कुर्वन्तु तथा भवन्तः कुर्वन्तु प्रीतिस्निग्धेन चेतसा प्रीतिस्निग्धेन चेतसा ततः सर्वे समागम्य ततः सर्वे समागम्य वसिष्ठमिदमब्रुवन् वसिष्ठमिदमब्रुवन् यथोक्तं तत्सुविहितम् यथोक्तं तत्सुविहितम् न किञ्चित् परिहीयते न किञ्चित् परिहीयते यथोक्तं तत् करिष्यामः यथोक्तं तत् करिष्यामः न किञ्चित् परिहीयते न किञ्चित् परिहीयते ततः सुमन्त्रमानीय ततः सुमन्त्रमानीय वसिष्ठो वाक्यमब्रवीत् वसिष्ठो वाक्यमब्रवीत् निमन्त्रयस्व नृपतीन् निमन्त्रयस्व नृपतीन् पृथिव्यां ये च धार्मिकाः पृथिव्यां ये च धार्मिकाः ब्राह्मणान् क्षत्रियान् वैश्यान् ब्राह्मणान् क्षत्रियान् वैश्यान्
शूद्रांश्चैव सहस्रशः समानयस्व सत्कृत्या सर्वदेशेषु मानवान् मिथिलाधिपतिं शूरम् जनकं सत्यविक्रमम् निष्ठितं सर्वशास्त्रेषु तथा वेदेषु निष्ठितम् तमानय महाभागम् स्वयमेव सुसत्कृतम् पूर्वसंबंधिनं ज्ञात्वा ततः पूर्वं ब्रवीमिते तथा काशीपतिं स्निग्धम् सततं प्रियवादिनम् वयस्यं राजसिंहस्य स्वयमेवानयस्वः तथा केकय राजानम् वृद्धं परमधार्मिकम् श्वशुरं राजसिंहस्य सपुत्रं त्वमिहानय अङ्गेश्वरं महाभागम् रोमपादं सुसत्कृतम् वयस्यं राजसिंहस्य समानय यशस्विनम् प्राचीनान् सिन्धुसंवीरान् सौराष्ट्रेयांश्च पार्थिवान् दाक्षिणात्यान् नरेन्द्रांश्च समन्तानानयस्वः सन्ति स्निग्धाश्च ये चान्ये राजानः पृथिवीतले तानानय यथा क्षिप्रम् सानुगान् सह बान्धवान् वसिष्ठवाक्यं तच्छ्रुत्वा सुमन्त्रस्त्वरितस्तदा व्यादिशत्पुरुषांस्तत्र राज्ञामानयने शुभान् स्वयमेव हि धर्मात्मा प्रययौ मुनिशासनात् सुमन्त्रस्त्वरितो भूत्वा समानेतुं महीक्षितः ते च कर्मान्तिकाः सर्वे वसिष्ठाय च धीमते सर्वन्निवेदयन्ति स्म यज्ञे यदुपकल्पितम् ततः प्रीतो द्विजश्रेष्ठः तान् सर्वान् पुनरब्रवीत् अवज्ञया न दातव्यम् कस्य चिल्लीलयापि वा अवज्ञया कृतं हन्यात् दातारन्नात्र संशयः ततः कैश्चिदहोरात्रैः उपजाता महीक्षितः बहूनि रत्नान्यादाय राज्ञो दशरथस्य हि ततो वसिष्ठः सुप्रीतः राजानमिदमब्रवीत् उपजाता नरं व्याघ्र
राजानस्तव शासनात् राजानस्तव शासनात् मया च सत्कृताः सर्वे मया च सत्कृताः सर्वे यथार्हं राजसत्तमाः यथार्हं राजसत्तमाः यज्ञं च कृतं राजन् यज्ञं च कृतं राजन् पुरुषैः सुसमाहितैः पुरुषैः सुसमाहितैः निर्यातु च भवान् यष्टुम् निर्यातु च भवान् यष्टुम् यज्ञायतनमन्तिकात् यज्ञायतनमन्तिकात् सर्वकामैरुपहृतैः सर्वकामैरुपहृतैः उपेतं च समन्ततः उपेतं च समन्ततः द्रष्टुमर्हसि राजेन्द्र द्रष्टुमर्हसि राजेन्द्र मनसेव विनिर्मितं मनसेव विनिर्मितं तथा वसिष्ठवचनात् तथा वसिष्ठवचनात् ऋष्यशृङ्गस्य चोभयोः ऋष्यशृङ्गस्य चोभयोः शुभे दिवस नक्षत्रे शुभे दिवस नक्षत्रे निर्यातो जगतीपतिः निर्यातो जगतीपतिः ततो वसिष्ठप्रमुखाः ततो वसिष्ठप्रमुखाः सर्व एव द्विजोत्तमाः सर्व एव द्विजोत्तमाः ऋष्यशृङ्गं पुरस्कृत्य ऋष्यशृङ्गं पुरस्कृत्य यज्ञकर्मारभंस्तदा यज्ञकर्मारभंस्तदा यज्ञवाटगताः सर्वे यज्ञवाटगताः सर्वे यथा शास्त्रं यथा विधि यथा शास्त्रं यथा विधि इत्यार्षे इत्यार्षे श्रीमद्वाल्मीकि रामायणे श्रीमद्वाल्मीकि रामायणे आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे त्रयोदशः सर्गः त्रयोदशः सर्गः फलश्रुतिः फलश्रुतिः कुटुम्बवृद्धिं धनधान्यवृद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्या सुखमुत्तमं च स्त्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थम् श्रुत्वा शुभं काव्यमिदं महार्थम् प्राप्नोति सर्वां भुवि चार्थसिद्धिं प्राप्नोति सर्वां भुवि चार्थसिद्धिं श्रीरामचन्द्र परब्रह्मणे नमः श्रीरामचन्द्र परब्रह्मणे नमः ఈ విధంగా 8వ సర్గ మొదలు 13వ సర్గ వరకు ఆరు సర్గలు 163 శ్లోకాలు మన చేత అఖండంగా పారాయణ చేయబడ్డాయి. లోకంలో ప్రతి ఒక్కరికి కూడా నేర్చుకోవడం అనేది చూసి ఈ విషయం చాలామందికి అనుభవంలో ఉన్నదే. మాట్లాడడం దగ్గర నుంచి బట్టలు వేసుకోవడం దగ్గర నుంచి అందంగా అలంకరించుకోవడమో తలదువ్వుకోవడమో ఒక వ్యక్తిని పలకరించడమో ఒక సమాధానం చెప్పడమో ఇలా ప్రతి ఒక్కటి ఒకరు కూర్చోబెట్టి నేర్పిన దానికంటే తను గమనించి తెలుసుకున్న అంశాలు చాలా ఎక్కువగా ఉంటాయి. అందుకనే వాల్మీకి మహర్షి మనకు నేర్పించదలచిన దానిని చూపించి నేర్పించాలి అని ఈ మార్గాన్ని ఎన్నుకున్నారు. వేదాలు ఏ కొందరికో అందుబాటులో ఉండొచ్చు, ఆ వేదార్థాలు మరి ఏ కాస్త మందికో తెలిసి రావచ్చు, మరి వారు చెప్పినటువంటి ఆ మాటలు మరి ఏ కొద్ది మందికో రుచించవచ్చు, కానీ కావ్యమైతే అలా కాదు కనుక అని ఈ కావ్యశైలిని ఎన్నుకుని ఇంతవరకు మనం చెప్పుకున్నటువంటి ప్రతి కథ ఘట్టంలో ప్రతి భాగం కూడా మనకు దగ్గరగా ఉండేటటువంటి పాత్రలతో మనకు ఆ విషయాలన్నింటినీ పరిచయం చేస్తారు చేశారు చేస్తున్నారు వాల్మీకి మహర్షి. దశరథులు ఒకనొక సందర్భం పొందాలనుకున్న దాన్ని కోసం ఎంత తహతహలాడడం, దానికి అనువుగా ఉన్నటువంటి తన సుమంత్రులు అంటే ఒక మన నిజ జీవితంలో ఒక గృహస్థు ఒక ఇంటాయన ఆమె ఇల్లాలు ఏదైనా సమస్య వస్తే ఒకసారి చర్చించుకోవడం ఆగి ఆలోచించి నిదానంగా మంచి సలహా చెప్పడం ఏకప్రాణంగా ఒకటే మాట ఒకటే అభిప్రాయంగా అన్నట్లుగా వారు మసులుకుంటూ తీసుకున్నటువంటి నిర్ణయాల్ని అమలు చేయడం దానివల్ల మంచి మంచి జయాలు పొందగలగడం
ఇలాంటి ప్రక్రియలో భాగంగా అంటే ఇలాంటి లౌకిక సంసారంలో వశిష్ఠుల వంటి గురువులు మనకు ఎంతో దయ చూపడం ఆ రకంగా మనకు సహకారం పడేటటువంటి రోమపాదులు లాంటి వ్యక్తులు మనకి తారసపడుతూ ఉంటారు. ఆ ఘట్టం పరిశీలిస్తే వీరందరూ చెప్పిన విషయం బాగానే ఉంది, వచ్చిన కష్టం చాలా పెద్దది, అంతకంటే పెద్ద కష్టంగా ఉంది. అలాంటి మహర్షి కళ్ళు గప్పి అన్నట్లుగా ఈ మునిబాలకుణ్ణి మనం ఎలా తీగలుగుతాం అని అంటే సమస్య ఉపాయం, మళ్ళీ దీన్ని ఎలా నిర్వహించాలా అని ఆందోళన, సరే సలహా ఇచ్చిన వాళ్ళ మీద మనం జార్ల పడాల్సి రావడం, అమ్మో ఇది మనకే అంటుకుని మన పీక్కి చుట్టుకునేలా ఉందే అని వారు నెమ్మది నెమ్మదిగా జారుకునే ప్రయత్నాలు చేయడం, అంతటితో మొండితనంగా వారి మీద బలంగా రుద్దకుండా వారు చెప్పిన దాన్ని మరి కాస్త ఆగి ఆలోచించి అలకించడం. మరి ఆ రోమపాదుడికి ఆ గురువులు పురోహితులు అందరూ కూడా రాజా ఇది వేరే ఉపాయం ఉంది అని చెప్తే ఆ వారస్త్రీలను ప్రయోగించడం. అప్పుడు చెప్తారు ఒక రూపం ఒక రంగు ఒక రుచి ఏదీ తెలియని మునిబాలకుణ్ణి ఎలాగండి పట్టుకొచ్చేది అనుకున్న సందర్భంలో ఇంద్రియార్థై అభిమతై ఈ ఇంద్రియములు గ్రహించేటటువంటి అర్థములు ఆ విషయాలున్నాయే అవి ఎంతటి వారినైనా సరే ఇట్టే కట్టేసుకుంటాయి కనుక అవి అభిమతములు అందరికీ నచ్చేసేవి. ఆ రకంగా తినుబండారాలు మంచి రూపవంతంగా ఉండేటటువంటి స్వరూపాలు మంచి గానాలు ఈ రకంగా శబ్దము స్పర్శ రూపము రసము గంధము అని ఏ ఐదు విషయాలున్నాయో ఐదు విషయములు ఎటువంటివి నరచిత్త ప్రమాథిభిహి అన్నారు. చిలికేసేలాగా కదిలించేసేలాగా ఎంతటి వాడినైనా సరే కట్టి పడేసేలాంటివి కనుక వీటిని ప్రయోగించి మనం ఎక్కడ ధర్మం తప్పకుండా తెద్దాం అని వారు అనుకోవడం. మరి మన ఋష్యశృంగుల వారు ద్వైవిధ్యం బ్రహ్మచర్యస్య అన్నట్లుగా ద్వి అంటే సీతారాములు వారి పట్ల వి అంటే విశేషంగా ధ్యా అంటే ధ్యానం కలిగినటువంటి ఈ ద్వైవిధ్యమైన బ్రహ్మచర్యము పరమాత్మను ఆరాధించడమనే తపస్సు యందు నిష్ఠ కలిగినటువంటి వ్యక్తికి శ్రీరామానుగ్రహం పొందినవాడు ఎలాంటి పరిస్థితిలో కూడా చెడిపోడు అనడానికి ఒక ఆదర్శప్రాయంగా ఒక మోడల్గా నిలిచినటువంటి సందర్భం, అలాంటి మహనీయుడు అడుగుపెట్టిన చోటల్లా సుభిక్షం అనేటటువంటి దృష్టాంతం ఉదాహరణ, ఇవన్నీ కూడా మనం ఏ సమస్యను ఎంత దీటుగా ఎలా ఎదుర్కోగలుగుతాం, ఆ సమయానికి మనకి దైవం ఎలా కలిసి వస్తుంది అనడానికి మన సంసారంలో మన జీవితంలో దగ్గరగా ఉండేటటువంటి పాత్రలను పోల్చి చూసి నేర్చుకోమన్నట్లుగా ఉపదేశం చేశారు వాల్మీకి మహర్షి. ఆ ఘట్టాలన్నింటినీ తలుచుకుంటూ మనం ఇంతవరకు అఖండంగా పారాయణం చేసుకున్నాం. మరి ఇప్పుడు మంగళాంతంగా అన్నట్లుగా మరొక్కసారి మన కోదండరాముణ్ణి మంచిగా రెండు చేతులు జోడించి అన్నట్లుగా భజన చేద్దాం. దీనికి విశూచిక తర్వాత దీనికి కారకమైనటువంటి వ్యక్తి మన కొల్లూరి వందన గారు. వీరందరూ మీ అందరికీ వీరు సుపరిచితులే. అయితే ఎందుకు అసలు మనం ఇంత ఈ ప్రయత్నం అంతా చేస్తున్నాం అంటే ప్రతి ఒక్క దగ్గర కూడా మనకి వేదం శాస్త్రం ఉపదేశం చేస్తూనే ఉంటుంది, ఇష్టప్రాప్తి అనిష్ట పరిహారం. కనుక మనం ఏ ఇష్టప్రాప్తిని పొందదలిచామో దానికి ప్రతిబంధకంగా పానకంలో పుడకలాగా ఉండేటటువంటి ఈ క్రిమి కీటకాదుల యొక్క దుష్ప్రభావం మనయందు ఏకాస్త లేకుండా ఉండేందుకు గాను ఏ విశూచిక ఆ పరమాత్మను ఆరాధించి వరాలు పొంది లోకంలో ఇలాంటి వారిని అంతని కూడా ఆక్రమించి పీడించమని చెప్పిందే తడవుగా ప్రవర్తిస్తోందో, మహాప్రభో మేము ఆకోపకు చెందిన వాళ్ళం కాము మమ్మల్ని విడిచిపెట్టు అని ఆ విశూచికను ప్రార్థిస్తూ విశూచిక నివారక మహామంత్ర పారాయణం పిదప మనం ఈ గానార్చనను స్వామికి నివేదించుకుందాం. ముందుగా మనం ఇక్కడి నుంచి ఈ వాసిష్ఠ రామాయణంలో ఏకోన సప్తతి సమ సర్గ అంటారు, అంటే 169వ సర్గగా ఉన్నటువంటి దానిని పారాయణం చేసుకుని నవగ్రహ ధ్యానం వరకు అటు పిదప ఈ గానార్చనాన్ని జరుపుకుందాం. ఓం నమో వెంకటేశాయ. అథ శ్రీ వాసిష్ఠ మహారామాయణే వాల్మీకియే ఉత్పత్తి ప్రకరణే ఏకోన సప్తతి తమ సర్గ. శ్రీ వశిష్ఠ ఉవాచ
अथ वर्ष सहस्रेण ताम पितामह आययौ दारुणं हि तपस्सिद्ध्यै विषाग्निरपि शीतलः मनसैव प्रणम्यैनं सा तथैव स्थिरा सती कोमलः क्षुच्छमायालम् इति चिन्तान्विता भवत् आस्मृतं प्रार्थयिष्येऽहं वरमेकमिमं विभुम् अनायसी च श्यामहं जीवसूचिका अस्योक्त्या द्विविधा सूचिः भूत्वा लक्ष्याविशाम्यहं प्राणिनां सह सर्वेषां हृदयं सुरभिर्यथा यथाभिमतमेतेन ग्रसेयं सकलं जगत् क्रमेण क्षुद्विनाशाय क्षुद्विनाशः परं सुखम् इति सञ्चिन्तयन्तीन्ता उवाच कमलालयः अन्या दृश्यास्तथा दृष्ट्वा स्तनिता भ्ररवोपमम् ब्रह्मोवाच पुत्रिकर्कटिके रक्षः कुलशैलाभ्रमालिके उत्तिष्ठत्वं तु दुष्टोऽस्मि गृहाणाभिमतं वरम् कर्कट्युवाच भगवन् भूतभव्येश श्यामहं जीवसूचिका अनायसी च विधेर्पयसि चेद्वरम् श्रीवसिष्ठ उवाच एवमस्त्विति तामुक्त्वा पुनराह पितामहः सूचिका सोपसर्गात्वं भविष्यसि विसूचिका सूक्ष्मया मायया सर्वलोकहिंसां करिष्यसि दुर्भोजना दुरारम्भाः मूर्घा दुःस्थितयश्च ये दुर्देशवासिनो दुष्टाः तेषां हिंसां करिष्यसि प्रविश्या हृदयं प्राणैः पद्मप्रेहादिबाधनात् वातलेखात्मिका व्याधिः भविष्यसि विशूचिका सगुणं विगुणं चैव जनवासादयिष्यसि गुणान्वितचिकित्सार्थं मन्त्रो यन्तुमयोच्यते ब्रह्मोवाच हिमाद्रेरुत्तरे पार्श्वे कर्कटी नाम राक्षसी विशूचिकाभिधाना सा नाम्नाप्यन्याय बाधिका तस्याः मन्त्रः ॐ ह्रीं ह्रां ह्रीं राम विष्णुशक्तये नमः ॐ ह्रीं ह्रां ह्रीं राम विष्णुशक्तये नमः ॐ ह्रीं ह्रां ह्रीं राम विष्णुशक्तये नमः ॐ नमो भगवति विष्णुशक्तिमेना ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ नमो भगवति विष्णुशक्तिमेना ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ नमो भगवति विष्णुशक्तिमेना ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा इति मन्त्रे महामन्त्रम् यस्य वामकरोदरे मार्जयेदातुराकारम्
तेन हस्तेन संयुतः हिमशैलाभिमुखेन विद्रुतान्तां विचिन्तयेत् कर्कटीं कर्कशाक्रन्दां मन्त्रमुद्गरमर्दितां आतुरं चिन्तयेच्चन्द्रे रसायनहृदि स्थितम् अजरामरणयुक्तं मुक्तं सर्वाधिविभ्रमैः साधको हि शुचिर्भूत्वा स्वाचान्तः सुसमाहितः क्रमेणानेन सकलां प्रोच्छिनत्ति विशूचिकाम् इति गगनगतः त्रिलोकनाथः गगनकसिद्धगृहीता सिद्धमन्त्रः गतः उपगतशक्रवन्द्यमानः निजपुरम् अक्षयम् आयम् उज्ज्वलश्रीः इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे विशूचिकामन्त्रकथनं नाम एकोनसप्ततितमः सर्गः अथ धन्वन्तरि ध्यानम् अच्युतानन्दगोविन्द विष्णो नारायणामृत रोगान्मेनाशयाशेषान् आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं सभक्तेभ्योऽनुगृह्णन्तं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरि प्रचोदयात् अथ नवग्रह प्रार्थना आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्पदं शीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्री रिपुभयशमनं भार्गवः शौर्यमार्किः दीर्घायुः सैंभिकेयः विपुलतरयशः केतुः आचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेऽस्तु ग्रहाः कुर्वन्तु मङ्गलम्। श्रीमद्भागवतंलो యోంతః ప్రవిశ్య మమవాచ మిమాం ప్రసుప్తాం అని చెప్తారు కదా, అంటే నిద్రాణావస్థలో ఉన్నటువంటి నా మాటను ఆ పరమాత్మ ప్రేరేపిస్తారు అని ఒక తాత్పర్యం. నిజంగానే నేను ఈ విశూచిక మాటే మరిచిపోయాను. అంటే భగవంతుడు, మీరు నాయందు దృష్టి నిలపండరా, ఆ విశూచిక మాటే లేకుండా చేస్తాను అని మరపిస్తున్నట్లుగా భావన. దైవకార్యం ఎప్పుడైనా సరే ఇలా పండగలాగే సాగుతుంది. నచ్చిన వారికి దాని అనుభూతి, ఆ రసాస్వాదం ఇంత అంత అని చెప్పలేం. ఇలాగే మనం నిర్వహించుకునే మన ప్రతి కర్తవ్యం కూడా ఎంతో పండగలా మన రాముడు చొరవ చూపించి ఉత్తమమైనటువంటి ఫలితాల్ని సాధింపచేస్తూ మనల్ని అనుగ్రహించాలి అని, మనం చేసిన పొరపాట్లు ఏమైనా ఉంటే మన్నించమని క్షమాప్రార్థనతో మంగళాంతంగా మన ఈనాటి కార్యక్రమాన్ని ముగించుకుందాం. మనందరం కలిసి క్షమా ప్రార్థన దగ్గర నుంచి పఠిద్దాం. అధ క్షమా ప్రార్థన యదక్షర పద భ్రష్టం మాత్రాహీనం చ యద్ భవేత్ తత్ సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే. అధ భగవత్ సమర్పణం कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्
करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अथ मङ्गलं श्रीयकान्ताय कल्याण निधये निधयेर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। कृष्णो परमं पदगुं सदा पश्यन्ति सूरजः दिवि वचक्षुरा ततम् विपन्यवो जागृहासंविन्धते। विष्णोर्यत्परमं पदं मङ्गलं कोसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनुजाय सार्वभौमाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఆపద మొక్కులవాడ అనాథ రక్షక గోవింద గోవింద శ్రీ శ్రీనివాస శ్రీ తిరుమలేశ గోవింద గోవింద జై శ్రీరామ్ జై శ్రీరామ్ జై జై శ్రీరామ్ జై జై శ్రీరామ్।